ನಾರಾಯಣೀಯಂ ಅಧ್ಯಾಯ 25 ನರಸಿಂಹಾವತಾರ ವರ್ಣನಂ ಶಾರ್ದೂಲವಿಕ್ರೀಡಿತಂ. ಸ್ತಂಭೆ ಘಟ್ಟಯತೋ ಹಿರಣ್ಯಕಶಿಪೋ ಕರ್ಣೌ ಸಮಾಚೂರ್ಣಯನ್ನಾಘೂರ್ಣ ಜಗದಂಡಕುಂಡಕುಹರೋ ಘೋರಸ್ತವಾಭೂದ್ರವಃ. श्रुत्वायं किल दैत्यराजहृदये पूर्वं कदाप्यश्रुतं कम्पः कश्चन सम्पपात चलितोऽप्यम्भोजभूर्विष्टरात्। सत्कर्त्रे नमः। दैत्ये दिक्षु विसृष्टचक्षुषि महासंरम्भिणि स्तम्भतः सम्भूतं न मृगात्मकं न मनुजाकारं वपुस्ते विभो। किं किं भीषणमेतदद्भुतमिति व्युद्भ्रान्तचित्ते सुरे विस्फूर्जद्दमलोग्ररोमविकसद्वर्ष्मा समाजृम्भताः। सत्कृताय नमः। तप्तस्वर्णसवर्णघूर्णदतिरूक्षाक्षं सटाकेसरत्प्रोत्कम्पप्रनिकुम्बिताम्बरमहो जीयात्तवेदं वपुः। व्यात्तव्याप्तमहादरीसकमुखं खड्गोग्रवल्गन्महाजिह्वा निर्गमदृश्यमान सुमहादंष्ट्रायुगोड्डामरं साधवे नमः। उत्सर्पध्वनिभङ्गभीषणहनुं हृस्वस्तवीयस्तरग्रीवं पीवरदोषतोद्गतनखक्रूरांशुदूरोल्बणं व्योमोल्लङ्घिघनाघनोपमघन प्रध्वाननिर्धावितस्पर्धानुप्रकरं नमामि भवतस्तन्नारसिंहं वपुः। जह्नवे नमः। नूनं विष्णुरयं निहन्म्यमुमिति भ्राम्यद्गदाभीषणं दैत्येन्द्रं समुपाद्रवन्तमधृथा दोर्भ्यां पृथुभ्याममुं वीरो निर्गणितोऽथ खड्गफलके गृह्णन् विचित्रश्रमान् व्यावृण्वन् पुनरापपात भुवनग्रासोद्यतं त्वामहो। नारायणाय नमः। भ्राम्यन्तं दितिजादमं पुनरपि प्रोद्गृह्य दोर्भ्यां जवाद् द्वारे थोरुयुगे निपात्य नखरान् व्युत्काय वक्षो भुवि निर्भिन्दन्नदिगर्भनिर्भरगलद्रक्ताम्बु बद्धोत्सवं पायं पायमुदैरयो बहुजगत्संहारि सिंहारवान्। नराय नमः। त्यक्त्वा तं हतमाशुरक्तलहरी सिक्तोन्न मद्वर्ष्मणि प्रत्युत्पत्य समस्तदैत्यपटलीं चाखाद्यमाने त्वयि भ्राम्यद्भूमिविकम्पिताम्बुधिकुलं व्यालोलशैलोत्करं प्रोत्सर्पत्कचरं चराचरमहो दुस्तामवस्थां ददौ। असङ्ख्येयाय नमः। तावन्मांसवपाकरालवपुषं घोरान्त्रमालाधरं त्वां मध्ये सबमिद्धरोषमुषितं दुर्वारगुर्वारवम् अभ्येतुं न शशक कोऽपि भुवने दूरे स्थिता भीरवः। सर्वे शर्वविरिञ्च वासवमुखा प्रत्येकमस्तोषता। अप्रमेयात्मने नमः। भूयोऽप्यक्षतरोषधाम्नि भवति ब्रह्माज्ञया बालके प्रह्लादे पदयोर्नमत्यपभये कारुण्यभाराकुलः। शान्तस्त्वं करमस्य मूर्ध्नि समधा स्तोत्रैरथोद्गायतस्तस्या कामधियोऽपि ते नितवरं लोकाय चानुग्रहं। विशिष्टाय नमः। एवं नाटितरौद्रचेष्टितविभो। शीतापनीयाभिधश्रुत्यन्तस्फुटगीत सर्वमहिमन्नत्यन्तशुद्धाकृते। तत्तादृग्निखिलोत्तरं पुनरहो कस्त्वां परो लङ्घयेत्। प्रह्लादप्रिय हे मरुत्पुरपते सर्वामयात् पाहि मां। शिष्टकृते नमः। इति पञ्चविंशदशकं समाप्तम्। श्रीमद्भागवतसप्तमस्कन्धपरिच्छेदः समाप्तः। नारायण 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 नारायण।